हरिः ओं श्रीगुरुभ्यो नमः हरिः ओं मन्दस्मितशतकं वध्नीमो वयमञ्जलिं प्रतिदिनं बन्धच्चिदे देहिनां वध्नीमो वयमञ्जलिं प्रतिदिनं बन्धच्चिदेहिनां कन्दर्पागमतन्त्रमूलगुरवे कल्याणकेलीभुवे कन्दर्पागमतन्त्रमूलगुरवे कल्याणकेलीभुवे कामाक्ष्या घनसारपुञ्जरजसे चक्षुषा कामाक्ष्या घनसार पुञ्जरजसे कामद्रुह चक्षुषा मन्दारस्तबकप्रभा मदमुषे मन्दस्मितज्योतिषे मन्दारस्तबकप्रभा मदमुषे मन्दस्मितज्योतिषे बध्नीमो वयमञ्जलिं प्रतिदिनं बन्धच्चिदे देहिनां कन्दर्पागमतन्त्रमूलगुरवे कल्याणकेलीभुवे कामाक्ष्याघनसारपुञ्जरजसे मन्दारस्तबकप्रभा कामा मदमुषे मन्दस्मितज्योतिषे सध्रीचे नवमल्लिकासुमनसां नासाग्रमुक्तामणेः सध्रीचे नवमल्लिकासुमनसां नासाग्रमुक्तामणेः आचार्याय मृणालकाण्डमहसां नैसर्गिकायद्विषे आचार्याय मृणालकाण्डमहसां नैसर्गिकायद्विषे आचार्या स्वर्धुन्या सहयुध्वनेहि मरुचेः अर्धसनाध्यासी स्वधुन्या सहयुध्वने मरुचे अर्धसनाध्यासी स्मितमंजरी दवलिमा द्वैताय तस्मै नमः का स्मितमंजरी दवलिमा द्वैताय तस्मै नमः सध्रीचे नवमल्लिकासुमनसा नासाग्रमुक्तामणेः आचार्याय मृणालकाण्डमहसां नैसर्गिकाय द्विषे स्वर्धुन्या सहयुध्वनेहि मरुचेः अर्धासनाध्यासिने कामाक्ष्या स्मितमञ्जरीदवळि द्वैताय तस्मै नमः कर्पूरद्युतिचातुरीमतितरा अल्पीयसीं कुर्वती कर्पूरद्युतिचातुरीमतितराम् अल्पीयसीं कुर्वती दौर्भाग्यादयमेव संविदधते दोषाकरीणां त्रिषा दौर्भाग्यादयमेव संविदधति दौशाकरीणां तिषां शुल्लानेव मनोज्ञमल्लिनिकरान् पुल्लानपि व्यञ्जति शुल्लानेव मनोज्ञमल्लिनिकरान् पुल्लानपि व्यञ्जति कामाक्ष्या मृदुलस्मितां शुलहरी कामप्रसूरस्तु मे कामाक्ष्या मृदुलस्मितां शुलहरे कामप्रसूरस्तु मे कर्पूरद्युतिचातुरीमतितरा अल्पीयसीं कुर्वती दौर्भाग्यादयमेव संविदधति दोषा करीणां शुल्लानेव मनोज्ञमल्लिनिकरान् पुल्लानपि व्यञ्जति कामाक्ष्या मृदुलस्मितां शुलहरे कामप्रसूरस्तु मे या परिलसत्, कर्पूरले पायते या कर्पूरलेपायते यानिले क्षणरात्रिकान्तिततिषु ज्योत्स्ना प्ररोहायते यानिले क्षणरात्रिकान्तिततिषु ज्योत्स्ना प्ररोहायते या सौन्दर्यधुनीतरङ्गततिषु व्यानूलहंसायते या सौन्दर्यधुनितरङ्गततिषु ्यालोलहंसायते कामाक्ष्या शिशिरी करोतु हृदयं सा मे स्मितप्राचुरी कामाक्ष्या शिशिरी हृदयं सा मे स्मितप्राचुरी या पीनस्तनमण्डलोपरिलसत् या नीले क्षणरात्रिकान्तिततिषु ज्योत्स्ना प्ररोहायते या सौन्दर्यधुनीतरङ्गततिषु व्यानूलहंसायते कामाक्ष्या शिशिरीकरोतु हृदयं सा मे स्मितप्राचुरी येषां गच्छति पूर्वपक्षसरणिम् कौमुद्धतश्वेतिमा येषां गच्छति पूर्वपक्षसरणिं कौमुद्वतश्वेतिमा येषां सन्तत मारुक्षति तुला कक्ष्यां शरच्चन्द्रमाः येषां सन्तत तुला कक्ष्यां शरच्चन्द्रमाः येषामिच्छति कं अन्ते वसत्प्रक्रिया येषामिच्छति कं अन्ते वसत्प्रक्रिया कामाक्ष्या ममतां हरन्तु ममते हासत्पिशामङ्कुराः कामाक्ष्या ममतां हरन्तु ममते हासत्पिशामङ्कुराः येषां गच्छति पूर्वपक्षसरणिं कौमुद्वतश्वेति मा येषां सन्ततमारुरुक्षति तुला कक्षां शरच्चन्द्रमाः येषामिच्छति कम्भुरप्यसुलभा अन्ते वसत्प्रक्रिया कामाक्ष्या ममतां हरन्तु मम ते हासत्पिशामङ्कुराः आशासि मधुसन्ततं विदधती नैषा करीं व्याक्रिया आशासि मसुसन्ततं विदधती नैषा करीं व्याक्रिया काशानामभिमानभङ्गकलना कौशल्यमा बिभ्रती काशानामभिमानभङ्गकलना कौशल्यमा बिभ्रती ईशानेन विलोकिता सकुतुकं कामाक्षिते कल्मष ईशानेन विलोकिता सकुतुकं कामाक्षिते कल्मष क्लेशापायकरी चकास्ति लहरी मन्दस्मितज्योतिषा क्लेशापायकरी च कास्ति लहरी मन्दस्मितज्योतिषा आशासिमसुसन्ततं विदधति नैषाकरीं व्याक्रिया काशानामभिमानभङ्गकलना कौशल्यमा बिभ्रती ईशानेन विलोकिता सकुतुकं कामाक्षिते कल्मष क्लेशापायकरी चकास्ति लहरी मन्दस्मितज्योतिषा आरुढस्य समुन्नतस्तनतटी साम्राज्यसिंहासनम् आरुढस्य समुन्नतस्तनतटी साम्राज्यसिंहासनम् <ismaatika> कन्दर्पस्य विभोर्जगत्रयजय प्राकट्यमुद्रानि धेः कन्दर्पस्य विभोर्जगत्रयजय प्राकट्यमुद्रानि धेः यस्याश्चामरचातुरीं कलयते रश्मिच्छटा चञ्चला यस्याश्चामरचातुरीं कलयते रश्मिच्छटा चञ्चला सा मन्दस्मितमञ्जरी भवतु नः कामाय कामाक्षिते सा मन्दस्मितमञ्जरी भवतु नः कामाय कामाक्षिते आरूढस्य समुन्नतस्तनतटी साम्राज्यसिंहासनं कन्दर्पस्य विभोर्जगत्त्रय जय प्राकट्यमुद्रा यस्याश्चामरचातुरीं कलयते रश्मिच्छटा चञ्चला सा मन्दस्मितमञ्जरी भवतु नः कामाय कामाक्षिते शम्भोर्यापरिरम्भसम्भ्रमविधौ नैर्मल्यसीमानिधिः शम्भोर्यपरिरम्भसम्भ्रमविधौ नैर्मल्यसीमानिधिः गैर्वाणीवतरङ्गिनी कृतमृदुः यन्दां कलिन्दात्मजा गैर्वाणीवतरङ्गिनी कृतमृदुः यन्दां कलिन्दात्मजा कल्माशी कुरुते कलङ्कसुषमां चुम्बिनी कल्माशी कुरुते कलङ्कसुषमां कण्ठस्थलीचुम्बिनी कामाक्ष्यास्मितकन्दली भवतु नः कल्याणसन्दोहिनी कामाक्ष्यास्मितकन्दली भवतु नः कल्याणसन्दोहिनी शम्भोर्या शम्भोर्यपरिरम्भसम्भ्रमविधौ ನೈರ್ಮಲ್ಯ ಸೀಮಾ ನಿಧಿ ಗೈರ್ವಾಣೀವತರಂಗಿಣಿ ಕೃತ ಮೃದು ಎಂದಾಂ ಕಲಿಂದಾತ್ಮಜ ಕಲ್ಮಾಷಿ ಕುರುತೆ ಕಲಂಕ ಸುಷಮ ಕಂಠಸ್ಥಲಿ ಚುಂಬಿ ಕಾಕ್ಷ್ಯಾಸ್ಮಿತಕಂದಲಿ ಭವತುನಹ ಕಲ್ಯಾಣ ಸಂದೋಹಿನಿ जेतुं हारलतामिवस्तनतटी सञ्जग्मुषि सन्ततं जेतुं हारलतामिवस्तनतटी सञ्जग्मुषि सन्ततं गन्तुं निर्मलतामिवद्दिगुणिता मग्ना कृपा स्रोतसी गन्तुं निर्मलतामिवद्विगुणिता मग्ना कृपा स्रोतसी लब्धुम विस्मयनीयतामिव हरम् रागाकुलं कुर्वती लब्धुम विस्मयनीयतामिव हरम् रागाकुलं कुर्वती मंजुस्ते स्मितमंजरी भवभयम् मथ्ना तु कामाक्षि मंजुस्ते स्मितमंजरी भवभयम् मथ्ना तु जे तुम्हार लतामिवस्तन तटी संजग्मुषी संततम गंतुम निर्मलतामिव द्विगुणिता मग्ना कृपा स्रोतसी लब्धुम विस्मयनीयतामिव हरम रागा कुलम कुर्वती मंजुस्ते स्मित मंजरी श्वेतापि प्रकटं निशाकररु चां मालिन्यमातन्वती श्वेतापि प्रकटं निशाकररु चां मालिन्यमातन्वती सीतापि स्मरपावकं पशुपतेः सन्धुक्षयन्ति सदा सीतापि स्मरपावकं पशुपतेः सन्धुक्षयन्ति सदा स्वाभाव्या दधरा श्रिता पी नमताम् उच्चैर्दिशं ती गतिं स्वाभाव्या दधरा श्रिता पि नमताम् उच्चैर्दिशं ती गतिं कामाक्षिस्फुटमं तरा स्फुरतु नः त्वन्मन्दहा सप्रभा स्फुरतु नः स्वन्मन्दहासप्रभा श्वेतापि प्रकटं निशाकर चा मालिन्यमातन्वती शीतापि स्मरपावकं पशुपतेः सन्धुक्षयन्ती सदा स्वाभाव्या दधरा उच्चैर्दिशन्ती कामाक्षि स्फुटमं स्फुरतु नः त्वन्मन्दहासप्रभा वीसर वक्त्रश्री सरसिजले तरलित भ्रूवल्लिकल्लोलिते तर कालिं न दधति कटाक्षजनुषा माधुव्रतीं व्यापृतिं कालीं न दधति कटाक्षजनुषा माधुव्रतीं व्यापृतिं निर्निद्रामलपुण्डरीकककुहना पाण्डित्यमा बिभ्रती निर्निद्रामलपुण्डरीकककुहना पाण्डित्यमा बिभ्रती कामाक्ष्या स्मितचातुरी मम मनः कातर्यमुन्मूलयेत् कामाक्ष्यास्मितचातुरी मम मनः कातर्यमुन्मूलयेत् वक्त्रश्रीसरसिजले तरलित भ्रूवल्लिकल्लोलिते कालिं न दधति कटाक्षजनुषा माधुव्रतीं व्यापृतिम् निर्निद्रामलपुण्डरीककुहना का पाण्डित्यमाभिभ्रती कामाक्ष्यास्मितचातुरी मम मनः कातर्यमुन्मूलयेत् नित्यं बाधितबन्धुजीवमधरं मैत्रेजुषं पल्लवैः नित्यं बाधितबन्धुजीवमधरं मैत्रेजुषं पल्लवैः शुद्धस्य द्विजमण्डलस्य चतिरः कर्तारमप्याश्रिता शुद्धस्य द्विजमण्डलस्य चतिरः कर्तारमप्याश्रिता या वै मल्यवती सदैव नमता चेतः पुनीते या वै मल्यवती सदैव नमता चेतः पुनीते कामाक्ष्या हृदयं प्रसादयतु मे सा कामाक्ष्या हृदयं प्रसादयतु मे सा मन्दहासप्रभा नित्यं बाधितबन्धुजीवमधरं मैत्रेजुषं पल्लवैः शुद्धस्य द्विजमण्डलस्य च तिरः कर्तारमप्याश्रिता या वैमल्यवती सदैव नमता चेतः पुनीतेतरा कामाक्ष्या हृदयं प्रसादयतु मे सा मन्दः सप्रभा द्रुह्यन्ते तमसे मुहुक्कुमुदिनी साहायमा द्रुह्यन्ते तमसे मुहुक्कुमुदिनी साहायमा बिभ्रती याम ते चंद्र किशोर शेखरम पुहु सौधांगणे प्रेङ्खणम याम ते चंद्र किशोर शेखरम पुहु सौधांगणे प्रेङ्खणम ज्ञानाम् भो निधिवीचिकां सुमनसः कूलङ्कशाम् कुर्वति ज्ञानाम् भो निधिवीचिकां सुमनसः कामाक्ष्यास्मितकौमुदी हरतापोदयं कामाक्ष्यास्मितकौमुदी हरतु मे संसारतापोदयम् द्रुह्यन्ते तमसे मुहुक्कुमुदिनी साहायमाबिभ्रती यां ते चन्द्रकिशोरशेखरवपुः

काश्मीरद्रवधातु कर्दमरुचा कल्माशताम्बिभ्रती हंसौघैरिव कुर्वती परिचितिं हारीकृतैर्मौक्तिकैः हंसौघैरिव कुर्वती परिचितिं हारी वक्षो जन्म वक्षोजन्मतुषारशैलकटके सञ्चारमातन्वते कामाक्ष्या मृदुलस्मितद्युतिमयी भागीरथे भासते कामाक्ष्या मृदुलस्मितद्युतिमयी भागीरथे भासते काश्मीरद्रवधातु कल्मा शताम् बिभ्रती हंसौघैरिव कुर्वती परिचितिं हारीकृतैर्मौक्तिकैः वक्षो जन्म तुषारशैलकटके कामाक्ष्या मृदुलस्मितद्युतिमये भागीरथे भासते कम्बोर्वंशपरम्परा इव कृपा సం తానవల్లి భువ కంబోర్వశరంపరా ఇవ కృపా సనవల్లి భువ సంపుల్లస్త ఇవ ప్రసూరా మూర్త ప్రసాద ఇవ సంల్లస్త ఇవ ప్రసూమరా మూర్త ప్రసాద ఇవ వాక్పేయూషణ ఇవ త్రిపథా पर्याय भेद इव वाक्पेयोषकण इव त्रिपथगा पर्याय भेद इव भ्राजन्ते तव मंदहास किरणाः कांचीपुरी नायिके भ्राजन्ते तव मंदहास किरणाः कांचीपुरी कम्बोर्वंशपरम्परा इव कृपा सन्तानवल्लीभुवः सम्पुल्लस्तबका इव प्रसुमरा मूर्ता प्रसादा इव वाक्पीयूषकणा इव त्रिपथगा पर्याय भेदा इव भ्राजन्ते तव मन्दहासकिरणाः काञ्चीपुरी नायिके